शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परश्यतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमखिलमशं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनातः विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। विष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः खं कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मो
विज्ञानाय हृदयाय नमः। सहस्रमूर्तिः विश्वात्मा इति ऐश्वर्याय शिरसे स्वाहा। सहस्रार्चिः सप्तजिह्वा इति शक्त्यै शिखायै वषट्। त्रिसामा सामगस्सामेति बलाय कवचाय हुम्। रथाङ्गपाणिरक्षोभ्य इति नेत्राभ्यां वौषट्। शाङ्गधन्वा गदाधर इति वीर्याय अस्त्राय फट्। ऋतुः सुदर्शन काल इति दिग्बन्धः। ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणि विलसत्सैकते मौक्तिकानां। मालायदस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः। शुभ्रैरभैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः। आनन्दीनः पुनीयादरिनलिनगददा शङ्खपाणिरुमुकुन्दकः।
कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुरारोहो महातपाहे सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदं यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गददाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवोः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमानमेयात्मा महाद्विजः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः शरददृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषोऽनिमिषस्रग्विवाचस्पतिरुदारधिः अग्रणी ग्रामणीः श्रीमानान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपातो आवर्तनो निवृत्तात्मा सत्यवुत्सन्तमोगमः अह संवर्तः वपुर्दिननिलो धरण्यधरः सुप्रसादः प्रसन्नात्मा विश्वः विभुः सत्कर्ता सत्कृतः साधुर्जहुनुरुन्नो नायो नरः सङ्ख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः
क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचार प्रथमं परिकल्पते। आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषय पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः। त्रीं लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम्। पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा। भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुतयेव न संशयः। स्तुतयेव न संशयः। ॐ नमः इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम्। सर्वभूतनिवासोऽयसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते। ॐ नमः इति।
बालाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायणशं तमात्रं विमुक्तदुःखा सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। इति श्रीमहाभारते शतसाहस्रिकायां संहितायां वैयासिक्यामनुशासना पर्वान्तर्गतानुशासनिकपर्वणि मोक्षधर्मे भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् नामैकोनपञ्चशताधिकशततमोऽध्यायः। श्रीविष्णुसहस्रनामस्तोत्रं समाप्तम्। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु। सर्वासुदेवरमोऽस्तु श्रीवासुदेवनमोऽस्तु सर्वासुदेवरमोऽस्तु सहस्रनूति श्रीवासुदेवरमोऽस्तु सहस्रपूति श्रीवासुदेवरमोऽस्तु वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचार प्रथमं परिकल्पते। आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्
व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽयसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते। नम इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामावरानने। श्रीराम नाम वरानन नम इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे नमो ॐ नम इति। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच
स्तुता श्रीर्वासुदेव नमोऽस्तुता सर्वासुदेव नमोऽस्तुता सहस्रनूति श्रीवासुदेव नमोऽस्तुता सहस्रपूति श्रीवासुदेव नमोऽस्तुता शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरदवक्त्राद्या पारिषद्या परश्यतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये ॐ शुक्लवे व्यासं वसिष्ठनप्तारं शक्ते पौत्रमखिलमशं पराशरात्मजं वन्दे शुकतातं तपोनिधिम् विकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनातः विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषता युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा अप्येकं परायणं स्तुवन्तः खं कमर्चन्तः प्राप्नुयुर्मानवः शुभम् को धर्म
ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतां सुद्भवा भानुनिधि बीजा देवतूनां दमः सस्रेकसप्तहे पुट्ठवहां शुभलो देव इति परमामन्तम् शल्भदान्दके चट्के पुहि विलयम् शारीभदन्ताददाधर इत्यस्वन् रभागपाणिरंशुभायते नृत्वन् त्रिसामासावकः सनेति कवच वाणन्दं परब्रह्मयोनिः ऋतुः सदुर्शमः काला इति तत्तुन्धः सै विस्मरोपयितुच्चोरम् श्रेणहारिष्णवमेत्येके सहिष्ये तेरन्यासः कृष्णं विष्णुर्वशत्कार इत्युयष्टाचो नमः हंविकाशोद्धवो भानुरिति तर्जनीभ्यां नमः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मेति मध्यमाभ्यां नमः सुवर्णबिन्दुरक्षोभ्य इति अनामिकाभ्यां नमः निमिषो निमिषस्रग्वीति कनिष्ठिकाभ्यां नमः रथाङ्गपाणिरक्षोभ्य इति करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः सुरेतः सुमुखः सूक्ष्म इति ज्ञानाय हृदयाय नमः सहस्रमूर्तिः विश्वात्मा इति ऐश्वर्याय शिरसे स्वाहा सहस्रार्चिः सप्तजिह्व इति शक्यै शिखायै वषट् त्रिसामासामगस्सामेति बलाय कवचाय हुम् रथाङ्गपाणिरक्षोभ्य इति नेत्राभ्यां वौषट् शाङ्गधन्वा गदाधर इति वीर्याय अस्त्राय फट् ऋतुः सुदर्शन काल इति दिग्बन्धः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणि विलसत्सैकते मौक्तिकानां मालायदस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभैरदप्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगददा शङ्खपाणिरुमुकुन्दकः भूः पादौ यस्य नाभिर्विया दसुरनिलश्चन्द्रसूर्यौ
कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदयङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गददाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवोः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महाद्विजः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः शरददृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषोऽनिमिषस्रग्विवाचस्पतिरुदारधिः अग्रणी ग्रामणीः श्रीमानान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपातु आवर्तनो निवृत्तात्मा सत्यवुत्सन्तमोगमः अह संवर्तः वपुर्दिननिलो धरण्यधरः सुप्रसादः प्रसन्नात्मा विश्वः विभुः सत्कर्ता सत्कृतः साधुर्जहुनुरुन्नो नायो नरः सङ्ख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्घः
क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचार प्रथमं परिकल्पते। आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषय पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः। त्रीं लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम्। पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरो